श्रीगणेशाय नमः। अथ श्री सिद्धिलक्ष्मी स्तोत्र विनियोगः। ॐ अस्य श्री सिद्धिलक्ष्मी स्तोत्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः। सिद्धिलक्ष्मीर्देवता मम समस्त दुःख क्लेश पीडा दारिद्र्य विनाशार्थं सर्वलक्ष्मी प्रसन्नकरणार्थं महाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थं च सिद्धिलक्ष्मी स्तोत्र जपे विनियोगः करन्यासः। ॐ सिद्धिलक्ष्मी अंगुष्ठाभ्यां नमः। ॐ ह्रीं विष्णुहृदये तर्जनीभ्यां नमः। ॐ क्लीं अमृतानन्दे मध्यमाभ्यां नमः। ॐ श्रीं दैत्यमालिनी अनामिकाभ्यां नमः। ॐ तं तेजः प्रकाशिनी कनिष्ठिकाभ्यां नमः। ॐ ह्रीं क्लीं श्रीं ब्राह्मी वैष्णवी माहेश्वरी करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ सिद्धिलक्ष्मी हृदयाय नमः। ॐ ह्रीं वैष्णवी शिरसे स्वाहा। ॐ क्लीं अमृतानन्दे शिखायै वषट्। ॐ श्रीं दैत्यमालिनी कवचाय हुं। ॐ तं तेजः प्रकाशिनी नेत्रद्वयाय वषट्। ॐ ह्रीं क्लीं श्रीं ब्राह्मीं वैष्णवीं फट् महालक्ष्म्यै नमः। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेद्बालकुमारिकाम् ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययां विष्णुमानन्दमध्यस्थां ह्रींकारबीजरूपिणी। ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी। ॐ श्रीं दैत्यभक्षरदां शक्ति मालिनी शत्रुमर्दिनी तेजः प्रकाशिनी देवी वरदा शुभकारिणी। ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययां सिद्धिलक्ष्मी परालक्ष्मी लक्ष्यलक्ष्मी नमोस्तुते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभां तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थिताम् ओंकार परमानन्दं क्रियते सुखसम्पदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके प्रथमे त्र्यम्बका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पंचमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूला दशमे देवदेवता
एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका। एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः। सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा। एकमासं द्विमासं वा त्रिमासं च चतुर्थकं पञ्चमासं च षड्मासं त्रिकालं यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःख दरिद्राभयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः। अलक्ष्मीर्लभते लक्ष्मीम् अपुत्रः पुत्रमुत्तमाम्। धन्यं यशस्यमायुष्यं वह्नि चौरभयेषु च। शाकिनी भूतवेताल सर्वव्याधिनिपातके। राजद्वारे महाघोरे संग्रामे रिपुसङ्कटे। सभास्थाने श्मशाने च कारागेहारिबन्धने। अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं। स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते। या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे। श्वेते चाश्वयुते वृषे च युगले यज्ञे च युपस्थिते। शङ्खे देवकुले नरेन्द्रभवनी गङ्गातटे गोकुले। सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला। श्रीसिद्धिलक्ष्मी देव्यार्पणमस्तु। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेद्बालकुमारिकाम्। ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययां विष्णुमानन्दमध्यस्थां ह्रीङ्कारबीजरूपिणी। ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी। ॐ श्रीं दैत्यभक्षरदां शक्ति मालिनी शत्रुमर्दिनी। तेजः प्रकाशिनी देवी वरदा शुभकारिणी। ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी। आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययां। सिद्धिलक्ष्मी परालक्ष्मी लक्ष्यलक्ष्मी नमोस्तुते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभां तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थिताम्। ओंकार परमानन्दं क्रियते सुखसम्पदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। प्रथमे त्र्यम्बका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी। पंचमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी
नवमे खड्गत्रिशूला, दशमे देवदेवता, एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका। एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः, सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा। एकमासं द्विमासं वा त्रिमासं च चतुर्थकं, पञ्चमासं च षड्मासं त्रिकालं यः पठेन्नरः, ब्राह्मणाः क्लेशतो दुःख दरिद्राभयपीडिताः, जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः। अलक्ष्मीर्लभते लक्ष्मीम्, अपुत्रः पुत्रमुत्तमाम्, धन्यं यशस्यमायुष्यं वह्निचौरभयेषु च। शाकिनी भूतवेताल सर्वव्याधिनिपातके, राजद्वारे महाघोरे संग्रामे रिपुसङ्कटे, सभास्थाने श्मशाने च कारागेहारिबन्धने, अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं, स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते। या श्रीः पद्मवने कदम्बशिखरे, राजगृहे कुञ्जरे, श्वेते चाश्वयुते वृषे च युगले, यज्ञे च युपस्थिते, शङ्खे देवकुले नरेन्द्रभवनी, गङ्गातटे गोकुले, सा श्रीस्तिष्ठतु सर्वदा मम गृहे, भूयात् सदा निश्चला। श्रीसिद्धिलक्ष्मी देव्यार्पणमस्तु। ब्राह्मीं च वैष्णवीं भद्रां, षड्भुजां च चतुर्मुखां, त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां, पीताम्बरधरां देवीं नानालङ्कारभूषितां, तेजः पुञ्जधरां श्रेष्ठां ध्यायेद्बालकुमारिकाम्। ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययां, विष्णुमानन्दमध्यस्थां ह्रीङ्कारबीजरूपिणी। ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी। ॐ श्रीं दैत्यभक्षरदां शक्ति मालिनी शत्रुमर्दिनी, तेजः प्रकाशिनी देवी वरदा शुभकारिणी। ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी, आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययां। सिद्धिलक्ष्मी परालक्ष्मी लक्ष्यलक्ष्मी नमोस्तुते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभां, तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितं। ओंकार परमानन्दं क्रियते सुखसम्पदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। प्रथमे त्र्यम्बका गौरी, द्वितीये वैष्णवी तथा, तृतीये कमला प्रोक्ता, चतुर्थे सुरसुन्दरी, पंचमे विष्णुपत्नी च, षष्ठे च वैष्णवी तथा,
सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूला दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा एकमासं द्विमासं वा त्रिमासं च चतुर्थकं पञ्चमासं च षड्मासं त्रिकालं यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःख दरिद्राभयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः अलक्ष्मीर्लभते लक्ष्मीम् अपुत्रः पुत्रमुत्तमाम् धन्यं यशस्यमायुष्यं वह्नि चौरभयेषु च शाकिनी भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे संग्रामे रिपुसङ्कटे सभास्थाने श्मशाने च कारागेहारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं स्तुवन्ति ब्रह्मणा नित्यं दारिद्र्यं न च वर्धते या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च योपस्थिते शङ्खे देवकुले नरेन्द्रभवनी गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला श्रीसिद्धिलक्ष्मी देव्यार्पणमस्तु ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेद्बालकुमारिकाम् ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययां विष्णुमानन्दमध्यस्थां ह्रीङ्कारबीजरूपिणी ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी ॐ श्रीं दैत्यभक्षरदां शक्ति मालिनी शत्रुमर्दिनी तेजः प्रकाशिनी देवी वरदा शुभकारिणी ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययां सिद्धिलक्ष्मी परालक्ष्मी लक्ष्यलक्ष्मी नमोस्तुते सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभां तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितम् ओंकार परमानन्दं क्रियते सुखसम्पदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके प्रथमे त्र्यम्बका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी
पञ्चमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूला दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा एकमासं द्विमासं वा त्रिमासं च चतुर्थकं पञ्चमासं च षड्मासं त्रिकालं यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःख दरिद्रा भयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः अलक्ष्मीर्लभते लक्ष्मीम् अपुत्रः पुत्रमुत्तमां धन्यं यशस्यमायुष्यं वह्नि चौरभयेषु च शाकिनी भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे संग्रामे रिपुसङ्कटे सभास्थाने श्मशाने च कारागेहारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं स्तुवन्ति ब्रह्मणा नित्यं दारिद्र्यं न च वर्धते या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च योपस्थिते शङ्खे देवकुले नरेन्द्रभवनी गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला श्रीसिद्धिलक्ष्मी देव्यार्पणमस्तु ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेद्बालकुमारिकाम् ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययां विष्णुमानन्दमध्यस्थां ह्रीङ्कारबीजरूपिणी ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी ॐ श्रीं दैत्यभक्षरदां शक्ति मालिनी शत्रुमर्दिनी तेजः प्रकाशिनी देवी वरदा शुभकारिणी ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययां सिद्धिलक्ष्मी परालक्ष्मी लक्ष्यलक्ष्मी नमोस्तुते सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभां तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितम् ओंकार परमानन्दं क्रियते सुखसम्पदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके प्रथमे त्र्यम्बका गौरी द्वितीये वैष्णवी तथा
तृतीये कमला प्रोक्ता, चतुर्थे सुरसुन्दरी, पंचमे विष्णुपत्नी च, षष्ठे च वैष्णवी तथा, सप्तमे च वरारोहा, अष्टमे वरदायिनी, नवमे खड्गत्रिशूला, दशमे देवदेवता, एकादशे सिद्धिलक्ष्मीर्, द्वादशे ललितात्मिका। एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः, सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा। एकमासं द्विमासं वा त्रिमासं च चतुर्थकं, पञ्चमासं च षड्मासं, त्रिकालं यः पठेन्नरः, ब्राह्मणाः क्लेशतो दुःख दरिद्राभयपीडिताः, जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः। अलक्ष्मीर्लभते लक्ष्मीम्, अपुत्रः पुत्रमुत्तमाम्, धन्यं यशस्यमायुष्यं वह्नि चौरभयेषु च। शाकिनी भूतवेताल सर्वव्याधिनिपातके, राजद्वारे महाघोरे संग्रामे रिपुसङ्कटे, सभास्थाने श्मशाने च कारागेहारिबन्धने, अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं, स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते। या श्रीः पद्मवने कदम्बशिखरे, राजगृहे कुञ्जरे, श्वेते चाश्वयुते वृषे च युगले, यज्ञे च योपस्थिते, शङ्खे देवकुले नरेन्द्रभवनी, गङ्गातटे गोकुले, सा श्रीस्तिष्ठतु सर्वदा मम गृहे, भूयात् सदा निश्चला। श्रीसिद्धिलक्ष्मी देव्यार्पणमस्तु। ब्राह्मीं च वैष्णवीं भद्रां, षड्भुजां च चतुर्मुखां, त्रिनेत्रां च त्रिशूलां च, पद्मचक्रगदाधरां, पीताम्बरधरां देवीं, नानालङ्कारभूषितां, तेजः पुञ्जधरां श्रेष्ठां, ध्यायेद्बालकुमारिकाम्। ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययां, विष्णुमानन्दमध्यस्थां, ह्रीङ्कारबीजरूपिणी। ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी। ॐ श्रीं दैत्यभक्षरदां शक्ति मालिनी शत्रुमर्दिनी, तेजः प्रकाशिनी देवी, वरदा शुभकारिणी। ब्राह्मी च वैष्णवी भद्रा, कालिका रक्तशाम्भवी। आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययां। सिद्धिलक्ष्मी परालक्ष्मी लक्ष्यलक्ष्मी नमोस्तुते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभां, तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितं। ओंकार परमानन्दं क्रियते सुखसम्पदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके,
प्रथमे त्र्यम्बका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पंचमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूला दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा एकमासं द्विमासं वा त्रिमासं च चतुर्थकं पञ्चमासं च षड्मासं त्रिकालं यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःख दरिद्राभयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः अलक्ष्मीर्लभते लक्ष्मीम् अपुत्रः पुत्रमुत्तमाम् धन्यं यशस्यमायुष्यं वह्नि चौरभयेषु च शाकिनी भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे संग्रामे रिपुसङ्कटे सभास्थाने श्मशाने च कारागेहारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च योपस्थिते शङ्खे देवकुले नरेन्द्रभवनी गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला श्रीसिद्धिलक्ष्मी देव्यार्पणमस्तु। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेद्बालकुमारिकाम् ओंकारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययां विष्णुमानन्दमध्यस्थां ह्रींकारबीजरूपिणी ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी ॐ श्रीं दैत्यभक्षरदां शक्ति मालिनी शत्रुमर्दिनी तेजः प्रकाशिनी देवी वरदा शुभकारिणी ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययां सिद्धिलक्ष्मी परालक्ष्मी लक्ष्यलक्ष्मी नमोस्तुते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभां तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितां ओंकार परमानन्दं क्रियते सुखसम्पदा
सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके प्रथमे त्र्यम्बका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पंचमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूला दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा एकमासं द्विमासं वा त्रिमासं च चतुर्थकं पञ्चमासं च षड्मासं त्रिकालं यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःख दरिद्रा भयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः अलक्ष्मीर्लभते लक्ष्मीम् अपुत्रः पुत्रमुत्तमाम् धन्यं यशस्यमायुष्यं वह्निचौरभयेषु च शाकिनी भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे संग्रामे रिपुसङ्कटे सभास्थाने श्मशाने च कारागेहारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च युपस्थिते शङ्खे देवकुले नरेन्द्रभवनी गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला श्रीसिद्धिलक्ष्मी देव्यार्पणमस्तु ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेद्बालकुमारिकाम् ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययां विष्णुमानन्दमध्यस्थां ह्रीङ्कारबीजरूपिणी ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी ॐ श्रीं दैत्यभक्षरदां शक्ति मालिनी शत्रुमर्दिनी तेजः प्रकाशिनी देवी वरदा शुभकारिणी ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययां सिद्धिलक्ष्मी परालक्ष्मी लक्ष्यलक्ष्मी नमोस्तुते सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभां तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितां
ओंकार परमानन्दं क्रियते सुख संपदा सर्वमंगलमांगल्ये शिवे सर्वार्थ साधिके प्रथमे त्र्यंबका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुंदरी पंचमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूला दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा एकमासं द्विमासं वा त्रिमासं च चतुर्थकं पञ्चमासं च षड्मासं त्रिकालं यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःख दरिद्रा भयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः अलक्ष्मीर्लभते लक्ष्मीम् अपुत्रः पुत्रमुत्तमाम् धन्यं यशस्यमायुष्यं वह्नि चौरभयेषु च शाकिनी भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे संग्रामे रिपुसंकटे सभास्थाने श्मशाने च कारागेहारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं स्तुवन्ति ब्रह्मणा नित्यं दारिद्र्यं न च वर्धते या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च योपस्थिते शङ्खे देवकुले नरेन्द्रभवनी गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला श्रीसिद्धिलक्ष्मी देव्यार्पणमस्तु ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेद्बालकुमारिकाम् ओंकारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययां विष्णुमानन्दमध्यस्थां ह्रींकारबीजरूपिणी ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी ॐ श्रीं दैत्यभक्षरदां शक्ति मालिनी शत्रुमर्दिनी तेजः प्रकाशिनी देवी वरदा शुभकारिणी ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययां सिद्धिलक्ष्मी परालक्ष्मी लक्ष्यलक्ष्मी नमोस्तुते सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभां
तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितम् ओंकार परमानन्दं क्रियते सुखसम्पदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके प्रथमे त्र्यम्बका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पंचमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूला दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा एकमासं द्विमासं वा त्रिमासं च चतुर्थकं पञ्चमासं च षड्मासं त्रिकालं यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःख दरिद्रा भयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः अलक्ष्मीर्लभते लक्ष्मीम् अपुत्रः पुत्रमुत्तमाम् धन्यं यशस्यमायुष्यं वह्निचौरभयेषु च शाकिनी भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे संग्रामे रिपुसङ्कटे सभास्थाने श्मशाने च कारागेहारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं स्तुवन्ति ब्रह्मणा नित्यं दारिद्र्यं न च वर्धते या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च युपस्थिते शङ्खे देवकुले नरेन्द्रभवनी गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला श्रीसिद्धिलक्ष्मी देव्यार्पणमस्तु ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेद्बालकुमारिकाम् ओंकारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययां विष्णुमानन्दमध्यस्थां ह्रींकारबीजरूपिणी ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी ॐ श्रीं दैत्यभक्षरदां शक्ति मालिनी शत्रुमर्दिनी तेजः प्रकाशिनी देवी वरदा शुभकारिणी ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययां सिद्धिलक्ष्मी परालक्ष्मी लक्ष्यलक्ष्मी नमोस्तुते।
सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभां तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितम् ओंकार परमानन्दं क्रियते सुखसम्पदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके प्रथमे त्र्यम्बका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पंचमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूला दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा एकमासं द्विमासं वा त्रिमासं च चतुर्थकं पञ्चमासं च षड्मासं त्रिकालं यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःख दरिद्रा भयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः अलक्ष्मीर्लभते लक्ष्मीम् अपुत्रः पुत्रमुत्तमां धन्यं यशस्यमायुष्यं वह्नि चौरभयेषु च शाकिनी भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे संग्रामे रिपुसङ्कटे सभास्थाने श्मशाने च कारागेहारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं स्तुवन्ति ब्रह्मणा नित्यं दारिद्र्यं न च वर्धते या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च योपस्थिते शङ्खे देवकुले नरेन्द्रभवनी गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला श्रीसिद्धिलक्ष्मी देव्यार्पणमस्तु ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः पुञ्जधरां श्रेष्ठां ध्यायेद्बालकुमारिकाम् ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयमव्ययां विष्णुमानन्दमध्यस्थां ह्रीङ्कारबीजरूपिणी ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी ॐ श्रीं दैत्यभक्षरदां शक्ति मालिनी शत्रुमर्दिनी तेजः प्रकाशिनी देवी वरदा शुभकारिणी ब्राह्मी च वैष्णवी भद्रा कालिका रक्तशाम्भवी आकार ब्रह्मरूपेण ओंकारं विष्णुमव्ययम्
सिद्धिलक्ष्मी परालक्ष्मी लक्ष्यलक्ष्मी नमोस्तुते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभां तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितम् ओंकार परमानन्दं क्रियते सुखसम्पदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके प्रथमे त्र्यम्बका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पंचमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी नवमे खड्गत्रिशूला दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका। एतत् स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्या विचारणा। एकमासं द्विमासं वा त्रिमासं च चतुर्थकं पञ्चमासं च षड्मासं त्रिकालं यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःख दरिद्राभयपीडिताः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः। अलक्ष्मीर्लभते लक्ष्मीम् अपुत्रः पुत्रमुत्तमाम् धन्यं यशस्यमायुष्यं वह्नि चौरभयेषु च शाकिनी भूतवेताल सर्वव्याधिनिपातके राजद्वारे महाघोरे संग्रामे रिपुसङ्कटे सभास्थाने श्मशाने च कारागेहारिबन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपेन्नरः। ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं स्तुवन्ति ब्रह्मणा नित्यं दारिद्र्यं न च वर्धते। या श्रीः पद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च युगले यज्ञे च योपस्थिते शङ्खे देवकुले नरेन्द्रभवनी गङ्गातटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयात् सदा निश्चला। श्री सिद्धिलक्ष्मी देव्यार्पणमस्तु।